प्रियवाक्य प्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् प्रियं हि वक्तव्यं वचने का दरिद्रता। प्रियाः संस्कृत समाराधकाः श्रोतारः प्रियवाक्यैः लशिते अलङ्कृते च अस्मिन् संस्कृत साप्ताहिकीति प्रसारणे अहं पुनीत त्रिपाठी भवतां समेषाम् अभिनन्दनं करोमि, नमस्करोमि च। मे श्रोतृगणाः निरन्तर कार्यपथि गम्यमानः एव मनुष्यः निश्चप्रचं स्वीयलक्ष्यं समर्जयति। अत एव कार्यक्रमोऽयं प्रतिदिनं नैरन्तर्येण अधिगच्छति। अनेकान् विषयान् प्रसंगान् च आश्रित्य आगच्छन्तु साम्प्रतं शृण्वन्तु कार्यक्रमस्य सुभाषितक्रमम्। यः श्रावयति निधिः तिवारी। अतितृष्णा न कर्तव्या तृष्णां नैव परित्यजेत् शनैः शनैश्च भोक्तव्यम् स्वयं वित्तमुपार्जितम्। अर्थात अत्यधिक इच्छाएं नहीं करनी चाहिए, पर इच्छाओं का सर्वथा त्याग भी नहीं करना चाहिए। अपने कमाए हुए धन का धीरे धीरे उपभोग करना चाहिए। सुविदिताय ज्ञानपूरिताय सुभाषिताय धन्यवादाः। श्रोतारः कस्यचिदपि कार्यक्रमस्य उत वा विवरणस्य प्रसंग अपेक्षितो भवेत्, येन कारणेन विषयः सुस्पष्टो भविता। एतदर्थम् एतस्मिन् कार्यक्रमेऽपि प्रसंगं गायति सुमधुरस्वरेण वाद्ययन्त्रेण च अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। प्रातः स्मरामि रघुनाथ मुखारविन्दम् मन्दस्मितम् मधुरभाषि विशालभालम् कर्णावलम्बिचलकुण्डलशोभिगण्डम् कर्णान्तदीर्घनयनम् नयनाभिरामम्। भवते कर्णप्रियाय प्रसंगाय साधुवादाः। अयि सुरभारती अर्चकाः, अधुना यदा समाजे संक्षेपेण व्याख्यया एव जनानां जीवनं प्रचलति, तदा अस्मिन्नेव कार्यक्रमेऽपि संक्षेपेण जवीयगत्या च साप्ताहिकी वार्ताः पठति अस्माकं सहयोगिनी सुषमा शर्मा। प्रधानमन्त्रिणा नरेन्द्र मोदिना नवदिल्ल्यां वर्ल्ड फूड इंडिया एतस्याः प्रदर्शन्याः उद्घाटनं विहितम्। मिजोरम छत्तीसगढ़ विधानसभीय निर्वाचनानां कृते प्रचाराभियानानि द्रुतगत्या प्रचलन्ति। नामाङ्कन प्रक्रिया अपि तत्र प्रारब्धा जाता। भूटान देशीय नरेशः जिग्मे खेसर नामग्याल वांगचुक 8 दिवसीय भारत यात्रायै सम्प्राप्तवान्। राष्ट्रिय राजधान्यां क्षेत्रे विवर्धित वायोः प्रदूषण कारणात् निर्माण कार्याणि पूर्णतया प्रतिबन्धितानि। अपि च दिल्ल्याः प्राथमिक विद्यालयाः अपि प्रदूषण कारणात् 2 दिवसार्थं पिहिताः सन्ति। मे बान्धवाः आयान्तु सम्प्रति शृण्वन्तु ज्ञान विज्ञान उपभाग साक्षात्कारे प्रसंगेऽस्मिन् राष्ट्रिय शैक्षिक अनुसंधान प्रशिक्षण परिषदि सहायकाचार्यः डॉक्टर देवकी नंदन शर्म महाभागाः। तैः समं संवादं करोति अस्माकं सहयोगी सुरेश चंद्र शर्मणः। शृण्वन्तु तावत्। संस्कृत संस्कृति समाराधकाः प्रियाः श्रोतारः, भवतां समेषाम् एकवारं पुनः हार्दिकं स्वागतं साप्ताहिक्याः ज्ञान विज्ञान प्रभागेऽस्मिन्। मित्राणि,
आकाशवाण्याम् अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति नवदेहलीस्थस्य राष्ट्रिय शैक्षिक अनुसंधान प्रशिक्षण परिषदः संस्कृत सहायकाचार्याः डॉक्टर देवकी नंदन शर्म महोदयाः। शर्म महोदयाः संस्कृत भारती देहली प्रान्तस्य प्रान्त मन्त्री पदमपि निभालयन्ति। शर्म महोदयानां हर्षातिरेकाभिनन्दन वचोभिः आकाशवाणी पक्षतः अहं सुरेश चंद्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च व्याहरामि। धन्यवादाः सुरेश शर्मा महोदयाः। सर्वेभ्यः श्रोतृवर्येभ्यः नमो नमः। शर्म महोदयाः संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् वर्तमाने समये देशे संस्कृत भाषायाः का स्थितिः, भिन्नेषु राज्येषु संस्कृत भाषायै कानि संस्थानानि प्रकल्पितानि सन्ति इति ज्ञातुमिच्छामः। वर्तमाने संस्कृतस्य स्थितिः पश्यामश्चेत् संविधानस्य 8 सूच्यां संस्कृतमस्ति तथा हिंदी राजभाषारूपेण अस्ति। हिंदी तथा अन्य भारतीय भाषासु यदि नूतन शब्दानाम् आवश्यकता भवति चेत् संस्कृत भाषा द्वारा एव नूतन शब्दानां निर्माणं भवतु इति संविधाने उल्लिखितम् अस्ति। उत्तराखण्ड हिमाचलयोः द्वितीय राजभाषा संस्कृतम् अस्ति। राजस्थाने तु पृथक् रूपेण संस्कृत शिक्षा विभागः अपि अस्ति। विभिन्न राज्येषु संस्कृत अकादम्याः सन्ति, यथा उत्तराखण्ड संस्कृत अकादमी, हरियाणा संस्कृत अकादमी, राजस्थान संस्कृत अकादमी, देहली संस्कृत अकादमी। उत्तर प्रदेशे तु उत्तर प्रदेश संस्कृत संस्थानम् अस्ति। संस्कृत भाषायाः प्रचार प्रसारस्य कृते कार्यं कुर्वन्ति तादृशानि शताधिकानि संघटनानि अपि सन्ति। पठन पाठन दृष्ट्या पश्यामश्चेत् 18 संस्कृत विश्वविद्यालयाः सन्ति। तेषु 3 केन्द्रीय संस्कृत विश्वविद्यालयाः अपि सन्ति। केन्द्रीय संस्कृत विश्वविद्यालय देहल्याः तु अन्य राज्येषु अपि बहवः परिसराः अपि सन्ति। एवमेव अन्य महाविद्यालयेषु विश्वविद्यालयेषु अपि संस्कृत विभागाः प्रायशः सर्वत्र सन्ति। सम्पूर्ण देशे विद्यालयेषु तृतीय भाषारूपेण संस्कृत भाषायाः पाठनं तु भवति एव। न केवलं देशे अपि तु विदेशेषु अपि संस्कृतस्य पाठनं भवति। यथा 40 देशेषु 54,200 विश्वविद्यालयेषु संस्कृतस्य पाठनं भवति। जर्मनी देशे 12 विश्वविद्यालयेषु संस्कृतस्य पाठनं भवति। नेपाल देशे तु पृथक् रूपेण संस्कृत विश्वविद्यालयः अस्ति। गुरुकुलानि सन्ति, विद्यालयेषु अपि संस्कृतं पाठयन्ति। रोजगारदृष्ट्या पश्यामश्चेत् शिक्षा क्षेत्रे विद्यालय शिक्षकः तथा महाविद्यालय शिक्षक रूपेण अपि अवसरः अस्ति। पत्रकारिता क्षेत्रे बहवः पत्रपत्रिकानां प्रकाशनं भवति, तत्र प्रायशः अवसराणि सन्ति। तथा आकाशवाण्यां, दूरदर्शने प्रवाचक रूपेण, संपादक रूपेण अपि अवसराः सन्ति। एवमेव ज्योतिष क्षेत्रे, वास्तुशास्त्र क्षेत्रे, पौरोहित्य क्षेत्रे कथावाचक रूपेण, योगाचार्य रूपेण, आयुर्वेदिक चिकित्सक रूपेण, दार्शनिक रूपेण, मनोवैज्ञानिक रूपेण अपि बहवः अवसराः सन्ति। अधुना तु जनाः यूट्यूब माध्यमेन अपि संस्कृतं पाठयन्ति तथा यूट्यूब द्वारा संस्कृत चैनल तत्र समाचार इत्यादि अपि चालयन्ति। एवं प्रकारेण बहवः अवसराः सन्ति। मान्यवर्याः, यथा भवद्भिः उक्तं यत् देशे शताधिकाः संस्थाः संस्कृतभाषायाः प्रचारार्थं प्रसारार्थं च संलग्नाः, तत्र संस्कृतभारती या प्रमुखा संस्कृतसेवारूपा वर्तते तया कथं कार्याणि विधीयन्ते इति श्रोतुमिच्छामः। संस्कृतभारती विश्वव्यापी संघटनं वर्तते। 40 वर्षेभ्यः अनवरतं कार्यं करोति। संस्कृतं जनभाषा भवतु इति उद्देश्यं स्वीकृत्य पाठयेम संस्कृतं जगति सर्वमानवान्, ग्रामे नगरे समस्त राष्ट्रे रचयेम संस्कृत भवनम् इति लक्ष्यं स्वीकृत्य संस्कृतभारत्याः कार्यबलेन विश्वे सपाद 1 लाख शिबिराणां माध्यमेन कोटितः अपि अधिकाः जनाः संस्कृतं वदन्ति। तथा शिक्षक प्रशिक्षण माध्यमेन 1 लाख शिविर शिक्षकाणां प्रशिक्षणमपि संस्कृतभारती द्वारा कृतम्।
संस्कृत परिवार योजनायां मध्ये 6,000 संस्कृत कुटुंबानां निर्माणं तथा संस्कृत ग्राम योजनायां मध्ये 4 संस्कृत ग्रामाणां निर्माणं संस्कृत भारत्याः प्रयासेन जातं। 40 देशेषु संस्कृत भारत्याः कार्यम् अस्ति। तेषु 15 देशेषु 3,000 शिक्षण केन्द्राणि चलन्ति तथा देशे प्रतिवर्षं 100 आवासीय शिबिराणाम् अपि आयोजनं संस्कृत भारती करोति। 300 संस्कृत पुस्तकानां प्रकाशनं संस्कृत भारती द्वारा जातं। 50 ऑडियो वीडियो सांद्र मुद्रिकाणां निर्माणम् अपि संस्कृत भारती द्वारा कृतम्। प्रतिवर्षं संस्कृत भारती शलाका परीक्षायाः अपि आयोजनं करोति तथा पत्राचारद्वारा संस्कृतम् इति 13 भाषामाध्यमेन संस्कृत भारत्याः पाठ्यक्रमः चलति। अत्र पाठ्यक्रमे प्रवेश परिचय शिक्षा कोविद 66 मासात्मकं पाठ्यक्रमं चतुष्टयम् अस्ति। एवमेव संवादशाला संस्कृत भारत्याः प्रकल्पः अस्ति। तत्र देहल्यां तथा काश्यां चलति। 1 दिनाङ्कतः 14 दिनाङ्कपर्यन्तं 16 दिनाङ्कतः 29 दिनाङ्कपर्यन्तं मासे चक्रद्वयं भवति। आवर्षम् एषः प्रकल्पः चलति। यः कोऽपि अत्र आगत्य संस्कृत सम्भाषणे दक्षः भवितुं शक्नोति। सम्भाषण सन्देश इति मासिक पत्रिका बेंगलुरुतः प्रकाशितं भवति। ई-भारती सम्पत् अत्र डिजिटलाइजेशन संस्कृत ग्रन्थाणां संस्कृत भारती द्वारा चलति। विकिपीडिया इत्यस्य संस्कृत अनुवाद कार्यमपि संस्कृत भारती करोति। एवमेव संस्कृत विश्व पुस्तक मेला विश्व सम्मेलन इत्यादीनाम् अपि आयोजनं संस्कृत भारती द्वारा जातम्। विज्ञान प्रदर्शनी संस्कृते किं किं विज्ञानम् अस्ति इति आधारीकृत्य विज्ञान प्रदर्शन्याः आयोजनमपि संस्कृत भारती करोति। एवमेव वस्तु प्रदर्शनी इत्यस्यापि आयोजनं करोति। तथा संस्कृतस्य प्रचार प्रसार निमित्तं यूट्यूब, फेसबुक, ट्विटर, व्हाट्सएप द्वारा अपि भवति। अस्मिन् वर्षे एव नागपुर मध्ये लघु चित्रपटोत्सवस्य अपि आयोजनं संस्कृत भारती द्वारा कृतं। तत्र शॉर्ट संस्कृत फिल्म इत्यस्य प्रतियोगिता आसीत्। एवं प्रकारेण संस्कृतस्य प्रचार प्रसारस्य कृते संस्कृत भारती कार्यं करोति। शर्मा वर्याः संस्कृत भारती विषये भवदुक्तैः वचनैः अस्माकं श्रोतारः आनन्दिताः। एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्य समयः प्रकल्पितः। तदर्थम् आकाशवाणी पक्षतः एकवारं पुनः हार्दाः धन्यवादाः, सादरं प्रणामाः। धन्यवादाः सुरेश शर्मा महोदयाः। सर्वेभ्यः श्रोतृभ्यः पुनः पुनः नमस्कारान् वितीर्य विरमामि। प्रियाः श्रोतारः, संस्कृत जगति नानाविधाः कार्यक्रमाः, कार्यशालाः, संगोष्ठ्यश्च दृगोच्चरी भवन्ति। दिग्दर्शन प्रभागे कानि कानि कार्याणि विधीयमानानि इति प्रतिपादयति मम सहयोगी पुरुषोत्तम शर्मा। दिल्लीस्थस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरेण नवम्बर मासस्य 3 दिने क्षेत्रीय रूपक महोत्सवः आयोजितः। अयं महोत्सवः गोमतीनगरे भारतेन्दु नाटक अकादम्यां सम्पन्नः। मध्यप्रदेशस्य महर्षि सान्दीपनि राष्ट्रिय वेदविद्या प्रतिष्ठानेन बिहार भारत मिश्र संस्कृत महाविद्यालयेन च संयुक्तरूपेण अखिल भारतीया वैदिक संगोष्ठी आयोज्यते। गुरुवासरात् शनिवासरं यावत् संगोष्ठी प्रवर्तते। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयेन आचार्य प्रथम सत्रे प्रवेशाय आवेदनम् आहूयते। नामाङ्कनस्य अन्तिमो दिवसः नवम्बर मासस्य 11 दिवसः वर्तते। बिहारस्य पटनायां समग्र संस्कृत विकास समित्या चाणक्यनीतेः दार्शनिकाध्ययनम् इति विषये संगोष्ठी आयोजिता। अस्यां संगोष्ठ्यां विद्वद्भिः परिचर्चा विहिता। धन्यवादाः भवते। मे मित्राणि, आयान्तु बालेभ्यः विनिर्मिता सज्जिता च बालवल्लरी इति अनुभागं शृण्वन्तु। प्रभागोऽयं कथयति मम सहयोगिनी साधना शर्मा। बालः, अद्य अहं नारायण पण्डितेन रचिता हितोपदेशस्य प्रसिद्ध कथा वर्तते, तां श्रावयामि। कथायाः शीर्षकः अस्ति धूर्तः शृङ्गालः गजश्च। कस्मिंश्चित् वने कर्पूरी तिलक नाम्नः गजः आसीत्। तं दृष्ट्वा सर्वे शृङ्गालाः चिन्तयन्ति स्म यत् यदि सः कथञ्चित् हन्यते तर्हि तस्य शरीरेण अस्माकं मासं यावत् पोषणं भविष्यति।
एकः वृद्धः शृगालः प्रतिज्ञां कृतवान्। अहं तस्य बुद्धिशक्त्या हननं करिष्यामि इति सः धूर्तः कर्पूरीतिलक गजस्य समीपं गत्वा प्रणामं कृत्वा अवदत्, महाराज कृपया मयि कृपां करोतु। गजः अवदत्, कः त्वं? शृगालः उक्तवान्, वने निवसन्तः सर्वे पशवः तव कृते मां प्रेषितवन्तः, यत् अत्र राजानं विना वासः योग्यः नास्ति। अतः अस्मिन् वनराज्ये नृपस्य सर्वगुणैः अलङ्कृतैः त्वं मुकुटं शिरसि स्थापयतु। यथा राज्याभिषेककालः भवति भवन्तः शीघ्रमेव चलन्तु। इत्युक्त्वा सः उत्थाय गतः। ततः सः कर्पूरीतिलकः गजः राज्यस्य लोभे शृगालस्य पश्चात् धावति। धावने सति सः पङ्के निमग्नः जातः। अथ गजः वदत्, मित्र, अहं पङ्के निमग्नः, अधुना किं कर्तव्यम्? अहं पङ्के निपत्य म्रियमाणः अस्मि, मां पश्यतु। शृगालः हसन् अवदत्, महाराज, मम पुच्छः अस्य आश्रयं कृत्वा उत्तिष्ठ। यथा मम वचने विश्वासं कृतवान् तथा आश्रयहीनतया दुःखमनुभवतु। अथ बृहत् पङ्के निपतितं गजं सः खादितवान्। अतएव बालाः, यदि सत्सङ्गरतो भविष्यसि, अथ दुर्जन संसर्गे पतिष्यसि। भवत्यै धन्यवादाः। प्रियाः बान्धवाः, भारतं स्वीय पारस्परिक प्रेम्णे स्नेहाय एकतायै च ज्ञायते। नाना धर्म जाति भाषा भाषिते अस्मिन् राष्ट्रे एकतां स्वीय स्थानं भजते। एताम् एकतां विभिन्न भाषासु कथ्यते अस्माकं सहयोगिनया मुदिता वेतालेन। प्रथमं वाक्यमस्ति, महाभारत ग्रन्थः भारतस्य एकः प्रमुखः काव्यग्रन्थः अस्ति। पहला वाक्य है, महाभारत भारत का एक प्रमुख काव्य ग्रंथ है। सिंधी में महाभारत भारत जो मुख्य काव्य ग्रंथ आहे। द्वितीयं वाक्यमस्ति, अयं ग्रन्थः हिंदू धर्मे पंचम वेद रूपेण प्रसिद्धः अस्ति। दूसरा वाक्य है, इस ग्रंथ को हिंदू धर्म में पंचम वेद माना जाता है। सिंधी में हिन ग्रंथ खे हिंदू धर्म में पंचम वेद में मन्यो वेंदो आहे। तृतीयं वाक्यमस्ति, महाभारते प्रायः 10,000,000 श्लोकाः सन्ति। तीसरा वाक्य है, महाभारत में लगभग 1,10,000 श्लोक हैं। सिंधी में महाभारत में लगभग 1,10,000 श्लोक आहे। धन्यवादाः। प्रियाः श्रोतारः, भवतां समेषां प्रतिपुष्टि प्रक्रिया अस्मभ्यं सर्वदा प्रेरणादायका भवति। एतदर्थं भवन्तः कार्यक्रमसम्बद्धाः स्वीय प्रतिक्रियाः अस्माकं ईमेल सङ्केते प्रेषयन्तु। ईमेल सङ्केतो वर्तते sanskrit-saptahiki@gmail.com इति। साम्प्रतं भित्तौ स्थापिता घटिका सूचयति गमनवेलाम्। आगामि सप्ताहे नवीनम् अङ्कम् आदाय उपस्थिताः भविष्यामः। सम्प्रति अनुज्ञापयन्तु भवन्तः। सर्वेभ्यः सादरम् अभिवादनम्। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।